Krishna Mataji, now I am going to say the five slokas. Machitta madgata prana bodhayanta parasparam katayanta shyamam nityam tushyanti charamanti cha पृथ्वीत्वया धृता लोका देवी त्वं विष्णुना धृता त्वां च धारया मां नित्यं पवित्रं शासनं कुरु। योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ता तमो मता। योगस्था कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्यसिद्ध्य समो भूत्वा समत्वं योग उच्यते। तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मामुपयान्ति ते। Thank you. Hare Krishna Mataji.